शीलं शौचं क्रान्तिर्दाक्षिण्यं मधुरदाकुले जन्म न विराजन्ति हि सर्वे वित्तहीनस्य पुरुषस्य मानो वा दर्पो वा विज्ञानं विभ्रमः सुबुद्धिर्वा सर्वं प्रणश्यति समं वित्तविहीनो यदा पुरुषः प्रतिदिवसं याति लयं वसन्तवाताहृतेव शिशिरश्रीः बुद्धिर्बुद्धिमतामपि कुटुम्बचिन्तया सततं नश्यति विपुलमतेरपि बुद्धिः पुरुषस्य मन्दविभवस्य घृतलवणतैलतण्डुलवस्त्रेन्धनचिन्तया सततम् गगनमिव नष्टतारं शुष्कमिव सरश्मशानमिव रौद्रम् प्रियदर्शनमपि रुक्षं भवति गृहं धनविहीनस्य न विभाव्यन्ते लघवो वित्तविहीनाः पुरोऽपि निवसन्तः सततं जातविनष्टाः पयसामिव बुद्बुदाः पयसी सुकुलं कुशलं सुजनं विहाय कुलकुशलशीलविकलेऽपि आढ्ये कल्पतराविव नित्यं रज्यन्ते जननिवहाः विफलमिह पूर्वसकृतं विद्यावन्तोऽपि कुलसमुद्भूताः यस्य यदा विभवः स्यात् तस्य तदा दासतां यान्ति लघुरयमाहनलोकः कामं गर्जन्तमपि पतिं पयसां सर्वमलज्जाकरमिह यद्यत् कुर्वन्ति परिपूर्णाः।